ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम यो रयिवो रयिन्तमो यो द्युम्नैर्द्युम्नवत्तमः सोमः सुतः स इन्द्रतेऽस्ति स्वधापते मदाः यः शग्मस्तु विषग्मते रायो दामामतीनां सोमः सुतः स इन्द्रतेऽस्ति स्वधापते मदाः येन वृद्धो न शवसा तुरो न स्वाभिरूतिभिः सोमः सुतः स इन्द्रतेऽस्ति स्वधापते मदाः त्यमुवो अप्रहणं गृणीषे शवसस्पतिम् इन्द्रं विश्वासाहन्नरं मंहिष्ठं विश्वचर्षणिम् यं वर्धयन्तेद्गिरः पतिं तुरस्य राधसः तमिन्वस्य रोदसी देवी शुष्मं सपर्यतः तद्व उक्थस्य बर्हणेन्द्रा आयोपस्तृणीषणे विपो न यस्योतयो वियद्रोहन्ति सक्षिताः अविदद्दक्षं मित्रो न वेयान् पपानो देवेभ्यो वस्यो अचैत ससवांस्तौलाभिर्धौतरेभिरुष्यापायुरभवत्सखिभ्यः ऋतस्य पथिवेधा अपायिश्रिये मनांसि देवासो अक्रन्न दधा नो नाम महो वचो ओभिर्वपुर्दृशये एवेन्यो व्यावः द्युमत्तमन्दक्षन्धे ह्यस्मे सेधा जनानां पूर्वेररातेः वर्षे यो वयः कृणुहि शचे एभिर्धनस्य सातावस्मान् अविड्ढे इन्द्रतुभ्यमिन्मघवन्न भूम वयं दात्रे हरिवो मा विवेनः न किरापिर्ददृशे मर्त्यत्रा किमङ्गरध्रचोदनं त्वाहुः माजस्वने ऋषभनोररेथा माते रेवतः सख्येरिषामा पूर्वेष्ट इन्द्रनिश्रिधो जने एषु जह्यसुष्वीन् प्रवृहा प्रणतः उदभ्राणि एव स्तनयन्नियर्तेन्द्रो राधांस्यश्व्या निगव्या त्वमसि प्रदिवः कारुधा यामात्वा आदामा न आधवन्मघोनाः अध्वर्यो वीरप्रमहे सुतानामिन्द्राय भरसह्यस्य राजा यः पूर्व्याभिरुत नूतनाभिर्गेर्भिर्वा वृधे गृणतां ऋषीणाम् अस्य मदे पुरुवर्पांसि विद्वानिन्द्रो वृत्राण्यप्रतेजघान तमुप्रहो ओषिमधुमन्तमस्मै सोमं वीराय शिप्रिणे पिबध्यै पाता सुतमिन्द्रो अस्तु सोमं हन्ता वृत्रं वज्रेण मन्दसानः गन्ता यज्ञं परावतश्चिदच्छा वसुर्धे नाम विताकारुधायाः इदन्त्यत्पात्रमिन्द्रपानमिन्द्रस्य प्रियममृतमपाये मत्सद्यथा असौ मनसाय देवं व्या अस्मद्वेषो युयवद्व्यंहाः एनामन्दानो जहिषो रशत्रो ओञ्जामिमजामिं मघवन्नमित्रान् अभिषेणान् अभ्या आदेदिशानान् परा च इन्द्रप्रमृणा जहे च आसुष्मा नो मघवन्निन्द्रपृत्स्वा अस्मभ्यं महिवरिवः सुगङ्काः अपान्तो कस्य तनयस्य जेष इन्द्रसूरेन् कृणुहि स्मा नो अर्धम् आत्वा हरयो वृषणो युजाना वृषरथासो वृषरश्मयोत्याः अस्मत्राञ्चो वृषणो वज्रवाहो वृष्णे मदाय सुयुजो वहन्तो आते वृषन् वृषणो द्रोणमस्थुर्घृतपृशो नोर्मयो मदन्तः इन्द्रप्रतुभ्यं वृषभिः सुतानां वृष्णे भरन्ति वृषभाय सोमं वृषा आसि दिवो वृषभः पृथिव्या वृषा सिन्धूनां वृषभस्तियानां वृष्णे त इन्दुर्वृषभपीपाय स्वादोरसो मधुपेयो वराय अयं देवः सहसा जायमान इन्द्रेण युजा पणिमस्तभायत अयं स्वस्य पितुरायुधानीन्दुरमुष्णाद शिवस्य मायाः
अयमकृणो दुषसः सुपत्नी रजं सूर्ये अदधाज्योतिरन्तः अयं त्रिधातु दिविरोचनेषु त्रितेषु विन्ददमृतन्निगूढम् अयं द्यावा पृथिवी विष्कभायदयं रथमयुनक् सप्तरश्मिम् अयं गोषुषच्च अपक्वमन्तः सोमो दाधारदशयन्त्रमुत्सम् ॐ शान्तिः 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 हरिः ॐ।